द्यौर्वरिणान्तरिक्षं महित्वा उपस्थे देव्यतिग्निमन्नादमन्नाध्यायादते सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यदन्ति सप्तयोनि आवृणस्व घृतेन स्वाहा विद्वाननुष्टुभृतेन नमाहुतिञ्जुहामि मनसा प्रजापतये स्वाहा सर्वेषामधिपतिः परमपुराणः लोकानामजिताजितात्मन् भवते भवाय सुसूक्ष्मः सर्वः सर्वेषामन्तरात्मा तस्तुस्तस्तु शाञ्जङ्गमो जङ्गमानां विभवोद्भवाय ज्योतिर्वापारमात्मिकं सर्वं विश्वभवं भवाय भूतं राहिन्मन्वरं वराय सुकृतं कृताय तस्मै वराय ईशिषे ईशो यस्मात् विततं वितत्यकं गन्धतं कामहुतो जुहोति अमृतं गच्छित्वा भूयः पराय रायामीशो रहितः भरन्त्या राम राम वहन्त्या महितः परिं राम राम धरते दरिद्रे राम महतोद्वहाय यो ब्रह्म शब्द प्रणव प्रदान शब्द शब्दान्तर।